श्रीगणेशाय नमः। अथ श्री शनिकवचम्। श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरम् सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीशनिदेवार्पणमस्तु। अथ राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं। सैन्हिकेयं करालास्यं लोकानां भयप्रदां। नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः। चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु ऊरू मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः।
राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचां केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचाम् वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं
वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। श्रीहनुमद्देवार्पणमस्तु। अथ श्री शनिकवचम्। श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिदेवार्पणमस्तु। अथ राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैन्हिकेयं करालास्यं लोकानां भयप्रदां। नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः। चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु ऊरू मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु
पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचां केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचां वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि
मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि श्रीहनुमद्देवार्पणमस्तु। अथ श्री शनिकवच श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीशनिदेवार्पणमस्तु। अथ राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैन्हिकेयं करालास्यं लोकानां भयप्रदां नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः
स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचां केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचम् वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां
नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं चकृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि श्रीहनुमद्देवार्पणमस्तु। अथ श्री शनिकवचा श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीशनिदेवार्पणमस्तु। अथ राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैन्हिकेयं करालास्यं लोकानां भयप्रदां नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ
पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचाम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचाम् वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्
उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि श्रीहनुमद्देवार्पणमस्तु। अथ श्री शनिकवचम् श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरम् सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीशनिदेवार्पणमस्तु। अथ राहु कवचम् प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैन्हिकेयं करालास्यं लोकानां भयप्रदां नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः
कण्ठं मे कण्ठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचां केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचम् वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः
स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं चकृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। श्रीहनुमद्देवार्पणमस्तु। अथ श्री शनिकवचम्। श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिदेवार्पणमस्तु। अथ राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैन्हिकेयं करालास्यं लोकानां भयप्रदां। नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः। चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान्।
नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचाम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचम् वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च
दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां, नमामि तं प्राञ्जलिराञ्जनेयम्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं, कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। श्रीहनुमद्देवार्पणमस्तु। अथ श्री शनिकवचम्। श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। 12ष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीशनिदेवार्पणमस्तु। अथ राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं। सैन्हिकेयं करालास्यं लोकानां भयप्रदं। नीलाम्बरः शिरः पातु
ललाटे लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचां केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचां वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः
पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं चकृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि श्रीहनुमद्देवार्पणमस्तु अथ श्री शनिकवचम् श्रीब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा 12ष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीशनिदेवार्पणमस्तु अथ राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं
सैन्हिकेयं करालास्यां लोकानां भयप्रदां नीलाम्बरः शिरः पातु ललाटे लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वदर्धं शरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्युनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आयोग्यमात्मविजयं च हि तत्प्रसादात् श्रीराहुदेवार्पणमस्तु। अथ केतुकवचां केतुं करालवदनं चित्रवर्णं किरीटिनां प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरुं पातु महाशीर्षो जानुनी मैत्तिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः योइदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् श्रीकेतुदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा कवचां वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खल हारटङ्कं दधानमच्छं तु सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत्
हनुमान् अञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि श्रीहनुमद्देवार्पणमस्तु।